श्रीरामो नाम राजर्ष्य धर्मे स्थितः सत्यप्राक्रमी जनकनंदिनी सीता पत्नीत्वेन स्वीकृतवान्। अयोध्याया दशरथो नाम राजा आसीत्। तस्य रामः ज्येष्ठपुत्रः धर्मे स्थितः गुणवान्। जनकस्य राज्ञः सुता सीता स्वयमेव वर अवरुणोत्। रामः शिवधनुः भग्नवान्। तदा विवाहः सम्पन्नः। कैकेय्याः इच्छया रामः 14 वर्षाणि वनगतः। सीता लक्ष्मणश्च अनुगतः। राक्षसराजः रावणः माया सीता हरति स्म। जातायुः प्रयासं कृतवान् परपतितः। हनुमान् लङ्का प्रति गत्वा सीता दृष्टवान्। रावणाय सन्देश दत्तवान् लङ्काच दग्धवान्। रामेण सुग्रीवेन सेनया सह रावणेन युद्ध कृतं। रावणोऽतः धर्मः विजयी अभवत्। रामः विजयी स्वगृहं प्रत्यागतः। राज्याभिषेकः अभवत्। रामराज्यस्य आरम्भः। जय श्रीराम। धर्मस्य पथ अनुचरामः।